वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां स्वागतं व्याहरामि। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बगोलायां व्याकरण विभागे सहायक आचार्य रूपेण अध्यापयन् अस्मि। अद्य भवतां कृते परमलघुमञ्जुषा नामके ग्रन्थे कारक निरूपणाख्ये प्रकरणे अयं द्वितीयः पाठः भवति। तदधिकृत्य अध्यापयिष्यामि भवतां कृते। अत्र ये मुख्याः अंशाः वर्तन्ते पाठ्यांशाः ते इत्थं सन्ति। प्राचीनोक्त कारकलक्षणं तन्निराकरणं च, तार्किकोक्त कर्तृत्वलक्षणं तद्दूषणं, ततः कर्मत्व विचारः, कर्मत्व विचारे तत्तदुदाहरण संचारः, तार्किकमते कर्मत्वं तत्खण्डनं, सकर्मकत्वाकर्मकत्वलक्षणं, करणत्व निरूपणं च। इत्येतान् विषयान् अधिकृत्य अध्यापयामि। अस्मात् पाठात् प्राग् भवद्भिः कारक निरूपणाख्ये प्रथमे पाठे ये विषयाः अधीताः तेषाम् एकवारम् अतीव संक्षेपेण स्मारणं कारयित्वा अस्य पाठस्य आरम्भं करिष्यामि। तत्र पाठे ग्रन्थकारेण उद्देश कथनत्वेन षट्कारकाणि कानि इति निरूप्य कर्तृत्वादिकारक विशेष निरूपणात् प्राग् कारक सामान्य लक्षणं क्रियानिष्पादकत्वं कारकत्वम् इति प्रोक्तम्। एतच्च करोति क्रियां निर्वर्तयति इति कारके इति सूत्रभाष्योक्त व्युत्पत्त्यनुसारेण तच्च कारकत्वं कर्त्रादीनां षण्णामपि संभवति। तत्प्रमाणयितुं ग्रन्थकारेण प्रकृत संदर्भे भाष्यकृता कृतः विचारः वाक्यपदीयस्य विवरणं च प्रस्तुतमासीत्। तत्रैव च कर्तृत्वं नाम किम् इत्युक्ते कर्तृत्वं च प्रकृतधातुवाच्य व्यापाराश्रयत्वम् इति कर्तृकारक लक्षणम् उक्त्वा तदैव स्वातन्त्र्यमपि इति निरूपितम् वाक्यपदीयोक्त दृष्टान्तेन। एवमेव कारकमात्रे प्रथमा इति वृत्तिकृदनुसारेण सूत्रकृन्मतरीत्या तु प्रातिपदिकार्थ एव प्रथमार्थः इति सिद्धान्तत्वेन उपस्थाप्य प्रथमायाः कारक विभक्तित्वोपपादनं च कृतम्। पाठान्ते तत्र संबोधन विभक्त्यर्थः विचारितः। संबोधन विभक्तेरपि अनुवाद्य विषयत्वात् प्रवर्तना विषयीभूत विधेय क्रियायाम् अन्वयात् क्रियाजनकत्वाच्च कारकत्वं भवति इति उपपाद्य प्रथमायाः कारक विभक्तित्वादेव आश्रयोवधिरुद्देश्यः संबंधः शक्तिरेव वा यथा यथं विभक्त्यर्थाः सुपां कर्मेति भाष्यतः इति अभियुक्तोक्तिः। सुपां कर्मादयोप्यर्थाः संख्या चैव तथा तिङां प्रसिद्धो नियमस्तत्र नियमः प्रकृतेषु वा इति भाष्योक्तिश्च संगच्छते इत्येते सर्वेपि विषयाः तत्र भवद्भिः विस्तरेण अधीता इति। ततः अग्रे अस्मिन् पाठे तार्किक अभिमतस्य कर्तृत्वलक्षणस्य ग्रन्थकारोक्तदिशा दूषणं विधाय ततः परं किं नाम कर्मत्वं, तत्र प्राचीनोक्त कारकत्वलक्षणम्, अनन्तरं कर्मत्व विषये तत्तदुदाहरणेषु कर्मत्वलक्षणोपपत्ति प्रदर्शनं, ततः तार्किकोक्त कर्मलक्षणे दोषोद्भावनं, शाब्दिकोक्त लक्षणेन च तत्तदुदाहरणानां संगतिः, प्रसंगात् सकर्मकाकर्मकत्वादि लक्षणं तादृश लक्षण स्वीकारे किं फलम् इत्यादीन् विषयान् विचारयिष्यामः। अत्र तत्र प्राचीनोक्तं कारकलक्षणं तस्य निराकरणं च सम्प्रति प्रस्तूयते। प्राचीनाः क्रियानिमित्तत्वं कारकत्वम् इति वदन्ति। निमित्तशब्दः अत्र कारणपरः, तथा च क्रियायाः कारणं कारकम् इति फलति। एवमुक्ते केचन दोषाः समापतन्ति अत्र लक्षणे। तथा हि चैत्रस्य तण्डुलं पचति इत्यादौ संबन्धिनी चैत्रे कारकत्वस्य अतिव्याप्तिः स्यात्, नाम कारकलक्षणस्य अतिव्याप्तिः स्यात्। यथा हि संप्रदाने दानानुमति प्रकाशनद्वारा दातरी संप्रदानत्वं तथैव तण्डुलादि द्वारा संबंधिनी चैत्रादौ
क्रियानिमित्तत्वम् अस्ति एव। अतः तद्वारणाय क्रियानिर्वर्तकत्वं वा कारकत्वम् इति वक्तव्यम्। विशेष्यतया क्रिया सुप्तिङ् अन्यतर विभक्त्यर्थे अन्वेति, विभक्त्यर्थश्च चेत्र घटादौ विशेष्यतयैव अन्वेति। षष्ठ्यर्थस्य तु तण्डुलादि नामार्थान्विततया क्रियान्वयित्वं नास्ति। अतएव षष्ठ्यर्थस्य उपपद विभक्त्यर्थस्य च नकारकत्वं क्रियान्वयाभावात्। उपपद विभक्तीनामपि संबंधः एव अर्थः। तथा च प्रकृते चैत्रस्य नकारकत्वं तस्य क्रियान्वयित्वाभावात्। चैत्रस्य पचति इत्यादावपि तण्डुलादि पद अध्याहारेणैव बोधः। षष्ठ्यर्थ संबंधस्य नामार्थेनैव क्रियायाः कर्मत्वादिना एव साकांक्षत्वेन संबंध क्रिययोः निराकांक्षत्वात्। एवञ्च क्रियान्वयाभावात् क्रियानिष्पादकत्वाभावाद्वा प्रकृते न चैत्रस्य कारकत्वम्। क्रियानिमित्तत्वे तु भवत्येव तस्यापि कारकत्वम् इत्यतः क्रियानिमित्तत्वं नकारकत्वं। किंच एवं स्वीकारे कारकेति सूत्रभाष्योक्त लक्षणस्यापि असंगति स्यात्। तथा हि तत्र करोति क्रियां निष्पादयति इति व्युत्पत्त्या क्रियाजनकत्वस्यैव कारकत्व स्वीकारः तत्र कृतः। तस्मात् भाष्य विरोधात् लक्षणविदम् उपेक्ष्यम्। एतावता प्राचीनोक्त कारक लक्षणम् उक्त्वा तस्य निराकरणं च कृतम्। अधुना तार्किकोक्त कर्तृत्व लक्षणं किं, तत्र के दोषाः, तत्र दूषणं विधाय तदपि निराक्रियते। तार्किकाः कारकान्तरा प्रयोज्यत्वे सति कारकचक्र प्रयोज्यत्व कर्तृत्वम् इति वदन्ति। कारकत्वं नाम कारकान्तरा प्रयोज्यत्वे सति कारकचक्र प्रयोज्यत्व कर्तृत्वम् इति। अचेतनेपि चेतनत्व आरोपेण इदं। तेन स्थाल्यादीनां कर्तृत्वम् उपपद्यते। तदयुक्तं। कुतः? स्थाली पचति, असि छिनत्ति इत्यादौ स्थाल्यादेः कारकचक्राप्रयोजकत्वात् कारकान्तर प्रयोज्यत्वाच्च कर्तृत्वं न स्यात् एवं उक्ते। स्थालीस्थे यत्ने पचिना कथ्यमाने इत्यादि भाष्यात् स्थाल्यादीनां स्वातन्त्र्ये लब्धे अपि न हि स्थाली देवदत्तादि प्रेरणां विना पक्तुं शक्नोति। तस्याः कारकान्तर प्रयोज्यत्वं तु नैव प्रतिकर्तुं शक्यते। अतः कर्तृत्वं हि धातुपात्त व्यापाराश्रयत्वमेव स्वीकार्यम् इत्यनया रीत्या तार्किकैः कर्तृत्वस्य लक्षणम् उक्तं तत्र दोषसत्वात् तद् निराक्रियते। निराकृतञ्च अधुना कर्मत्व निरूपणं सोदाहरणं क्रियते विस्तरेण। तत्र ग्रन्थकृत मतरीत्या कर्मत्वं नाम किम् इति पश्यामः। तत्र कर्मत्वञ्च प्रकृतधात्वर्थ प्रधानीभूत व्यापार प्रयोज्य प्रकृतधात्वर्थ फलाश्रयत्वेन उद्देश्यत्वम् इति। इदमेव कर्मलक्षणे ईप्सिततमत्वञ्च। तत्र इत्थं समन्वयः। हरिं भजति इत्यत्र प्रकृतधातुः भजधातुः। तद्धात्वर्थ प्रधानीभूत व्यापारः भजनानुकूल व्यापारः तत्प्रयोज्यं यत् प्रकृतधात्वर्थ फलं प्रीतिरूप फलं तदाश्रयत्वेन उद्देश्यत्वं हरेः वर्तते इति कृत्वा लक्षणसमन्वयः। सामान्यतस्तु धात्वर्थ रूप व्यापार रूपात् फलस्य साक्षादुत्पत्तिः। तथापि क्वचित् परंपरयापि भवति। यथा गामदोग्धि पयः इत्यत्र पयसः कर्मत्व सिद्धये व्यापार प्रयोज्यत्व निवेशः लक्षणे कृतः। प्रयोज्यत्वं तु साक्षात् वा परंपरया वा जन्यत्वम्। तत्र अंतस्थित द्रवद्रव्यनिष्ठ विभागानुकूल व्यापारानुकूल व्यापारः द्वधात्वर्थः। अत्र पयोवृत्ति विभागः तज्जनकः गोपवृत्ति व्यापारः। गोपवृत्ति व्यापारं विना पयसि व्यापार पूर्वक विभाग अनुत्पत्तेः। गोप व्यापारजन्यः गो व्यापारः धातुवाच्यः। तज्जन्यस्तु पयोनिष्ठ व्यापार पूर्वकः विभागः। तत्र पयोनिष्ठ व्यापारस्य विभाग नान्तरीयकत्वात् न धातुवाच्यता। एवञ्च विभाग रूप फलस्य गोपनिष्ठ प्रधान व्यापार जन्यत्वाभावात् कर्म संज्ञा न स्यात्। अतः साक्षात् परंपरा साधारणं प्रयोज्यत्वम् अत्र निवेशनीयम्। यद्यत्र साक्षात् व्यापार जन्यत्वम् इति उच्येत
तदा प्रधानीभूत गोपवृत्ति व्यापारजन्यत्वस्य गो व्यापारे एव सत्वात् विभागे तदभावेन पयसः कर्मत्वं न स्यात्। साक्षात् परंपरा साधारण प्रयोज्यत्व निवेशेतु प्रधान व्यापार प्रयोज्यत्वस्य विभागेपि सत्वात् तदाश्रयत्वेन पयसः कर्मत्व सिद्धिः। अत्र दलसार्थक्यं पश्यामः। तत्र प्रकृतधात्वर्थ प्रधानीभूत इत्यादि रीत्या यल्लक्षणम् उक्तं तत्र प्रयागात् काशीं गच्छति इत्यत्र प्रयागस्य कर्मत्व वारणाय प्रकृतधात्वर्थ फलम् इति निवेश्यते लक्षणे। तेन अत्र यो विभागः दृश्यते सः न प्रकृतधात्वर्थः, अयं विभागस्तु नान्तरीयकतया नाम अपरिहार्यत्वेन गमने सत्युत्पद्यते। अत्र प्रयोगे प्रकृतधातुः गमधातुः तद्धात्वर्थ व्यापारः उत्तरदेश संयोगानुकूल व्यापारः तत्प्रयोज्य प्रकृतधात्वर्थ फलं संयोगः तत्तु काश्याः एव न तु प्रयागस्य। अत्र केवलं यत्किंचित् फलमिति कथने तु विभागस्यापि फलत्वेन प्रतीयमानत्वात् तत्र अतिप्रसक्तिः स्यात् लक्षणस्य। तदेव उक्तं प्रयागस्य फलतावच्छेदक संबंधेन फलाश्रयत्वेन अनुद्देश्यत्वात्। फलतावच्छेदक संबंधस्तु स एव येन संबंधेन फलाश्रयत्व प्रकारिका इच्छा भवति स च तत्तद्धातु भेदात् भिन्नो भवति। अत्र उत्तरदेश संयोगानुकूल व्यापारेण काशी संयोगाश्रयो भवतु इच्छा विषयत्वेन काश्याः एव कर्म संज्ञा सिद्ध्यति। अतएव फलाश्रयत्वेन संबद्धुम् इष्यमाणस्य कर्म संज्ञा इति प्रसिद्धिः। अत्र कश्चन प्रश्नः। लक्षणे प्रकृतधात्वर्थ ग्रहणेनैव प्रयागात् काशीं गच्छति इति प्रयोगे प्रयागस्य कर्मत्व वारणात् उद्देश्यत्व निमेषः किमर्थः? यतः तत्र प्रकृतधात्वर्थ इति ग्रहणेन प्रकृतधातुः गमधातुः भवति, तस्मात् गमधातुः वर्तते चेत् तस्य यत्फलं संयोगः तस्य आश्रयः काशीरेव काशी भवति इति हेतोः प्रयागस्तु नैव भवति, तत्र कर्मत्वस्य वारणं संभवति इति कारणात् उद्देश्यत्व निवेशः किमर्थः इति प्रश्नस्य आशयः। अत्र उत्तरम् एवं वर्तते। उद्देश्यत्व निवेशस्य असाधारणं प्रयोजनं किञ्चित् वर्तते। तत्तु काशीं गच्छन् पथि मृतः इति प्रयोगे काश्याः फलाश्रयत्वाभावेपि फलाश्रयत्वेन उद्देश्य सत्वात् कर्मत्व साधनाय। तत्र काशीं गच्छन् पथि मृतः इत्यत्र स पथि मृतः इति हेतोः तस्य उत्तरदेश संयोगानुकूल व्यापारः संपूर्णतया न समाप्तः, तस्मात् फलमपि नोत्पन्नं। तर्हि फलाश्रयत्वाभावे काश्याः कर्मत्वं न स्यात्। अतः फलाश्रयत्वेन उद्देश्यत्वं तु तत्र वर्तते इति हेतोः तत्र कर्मत्वं सिद्ध्यति। अतः उद्देश्यत्व निवेशः। तदेव तत्र विव्रियते। काश्याः संयोगरूप फलाश्रयत्व उत्पत्तेः प्राक् कर्तुः मार्गेव मरणेन संयोगरूप फलोत्पत्तिः असंभवीनि तथा सति तदाश्रयत्वमपि काश्याः न संभवति, तदा अयं प्रयोगः न स्याद् इष्टश्च अयम्। अतः संयोगरूप फलाश्रयत्व उत्पत्तेः प्रागपि तस्याः फलाश्रयत्वेन उद्देश्यत्वं तु अस्ति, अतः न कापि अनुपपत्तिः तत्र। पुनः कश्चन प्रश्नः अत्र क्रियते। एवं उक्ते सत्यपि काशीं गच्छति चैत्रे, चैत्रः काशीं न गच्छति न प्रयागम् इत्यत्र प्रयागस्य फलाश्रयत्वेन उद्देश्यत्वाभावात् प्रकृत प्रयोगः एव न स्यात्, प्रयागस्य कर्मत्वं न स्यात् इति। इत्युक्ते अत्रोच्यते कर्मलक्षणे ईप्सिततमपदस्य स्वार्थविशिष्टयोग्यता विशिष्टे लक्षण तथा च प्रकृतधात्वर्थ प्रधानीभूत व्यापार प्रयोज्य प्रकृतधात्वर्थ फलाश्रयत्वेन उद्देश्यत्व योग्यता विशेष शालित्वं कर्मत्वं तच्च प्रयागस्यापि अस्ति उद्देश्यतायाः सामर्थ्येन युक्तत्वम् इति अभिप्रायः। सम्प्रति प्रयागगमनस्य असंभवेपि अनन्तरं प्रयागगमनस्य संभवात्। नेक्स्ट अनेनैव च उद्देश्यत्व योग्यताशालित्व व्याख्यानेन किं ग्रामं गच्छति अथवा ओदनं पचति इति प्रश्ने न ग्रामं गच्छति न च ओदनं पचति इत्यादि प्रयोगाः व्याख्याताः। यत्र तु ताडनादिना पराधीनतया विषभोजनादिकं तत्र विषादिः तादृशफलाश्रयत्वेन उद्देश्यत्वमेव। अतएव आतश्च विषमीप्सितं तद्भक्षयति ताडनात्
इत्यादि भाष्यं संगच्छते। एतेन कशाभिहतः कारागारं गच्छति इति व्याख्यातं। सर्वत्रापि योग्यता विशेषशालित्वे नाम उद्देश्यता सामर्थ्य विशेषयुक्तत्वम् अस्ति इति कृत्वा सर्वत्रापि कर्मत्वं सूपपन्नम्। एवं कालत्रये काशीगमनशून्ये चैत्रे काशीं गच्छति इति वारणाय योग्यता विशेषशालित्वे नाम विशेष इति पदं निवेश्यते। तेन उद्देश्यता योग्यता भावेपि तादृश योग्यता विशेषराहित्येन कर्मत्ववारणं क्रियते। किंच एतादृश स्थले तद्विशेषवत्वेपि अनुभव एव निषेध प्रयोजकः। तेन वक्ता तादृशं पुरुषं जानन् अयं काशीं न गच्छति इति प्रयोगं तु करोत्येव। तत्र कस्य वा प्रतिबन्धकम् इति, कस्य वा विप्रतिपत्तिरिति। अत्र पुनः प्रश्नः, अन्नं भक्षयन् विषं भुङ्क्ते ग्रामं गच्छन् तृणं स्पृशति इत्यादौ विषतृणयोः उद्देश्यत्वाभावात् कथं कर्मत्वम् इति चेत् अत्र तथायुक्तं चानीप्सितम् इति लक्षणान्तरात् तदुत्पत्तिः नाम कर्मत्वोत्पत्तिः। तथा च अत्र लक्षणम् एवं फलति, प्रकृतधात्वर्थ प्रधानीभूत व्यापार प्रयोज्य प्रकृतधात्वर्थ फलाश्रयत्वम् अनीप्सित कर्मत्वम् इति। प्रयागात् काशीं गच्छति इत्यत्र प्रयागस्य कर्मत्ववारणाय प्रकृतधात्वर्थ फल इति तत्र निवेश्यते, फलमिति निवेश्यते। द्वेष्य उदासीन कर्म संग्रहार्थम इदं लक्षणम् उक्तम्। ततः तत्र दुहादीनां द्विकर्मकाणां व्यापारद्वयार्थकत्वे अकथितञ्च इति व्यर्थं पूर्वेणैव सिद्धेः। नाम कर्तुरीप्सितमं कर्म इति सूत्रेणैव सिद्धे व्यापारद्वयार्थकत्वे दुहादीनां तत्र अकथितञ्च इति व्यर्थम् इति आक्षेपः। इति चेत् एकव्यापारबोधकत्वपक्षे तु षष्ठीबाधनार्थमिदं। तत्पक्षे कर्मसम्बन्धित्वे सति अपादानादिविशेषाविवक्षितम् अकथितकर्मत्वम् इति अत्र लक्षणं भवति। तृतीयलक्षणं गां दोग्धीपय इत्यादौ गाम् इत्यस्य कर्मत्वसिद्धिः तल्लक्षणेन सिद्ध्यति। अत्र अयमर्थः गौः पयः त्यजति, देवदत्तः गवा पयस्त्याजयति इत्याद्यर्थस्यापि प्रतीत्या पयोनिष्ठ विभागानुकूल गोनिष्ठ व्यापारानुकूल व्यापारादि दुहादि धात्वर्थः। अत्र पक्षे फलद्वयस्य उपादानात् कर्तुरीप्सितमम् इति सूत्रेणैव गोः पयसश्च कर्मत्वं सिद्धं। किन्तु यदा गोनिष्ठ व्यापारादेः प्रतीत्यभावेपि दुहादेः प्रयोगः दृश्यते तदा पयोनिष्ठ विभागानुकूल व्यापारादिरेव धात्वर्थः इति पक्षः। तथा च अपादानत्वाद्यविवक्षायाम् अन्येन असिद्ध कर्मत्वार्थम् अकथितञ्च इति सूत्रम् आवश्यकम्। प्रकृतसूत्राभावे अपादानत्वाद्यविवक्षायां सम्बन्धषष्टिः स्यात्, तद्बाधनार्थं सूत्रम् आवश्यकम्। एकव्यापारबोधकत्वपक्षे उपर्युक्तपरिष्कृत कर्मलक्षणं तृतीयम्। अत्र इदं बोध्यम्। अंतस्थित द्रवद्रव्य विभागानुकूल व्यापारः द्वधात्वर्थः। अत्र गोः अपादानत्व विवक्षायाम् अनेन कर्मत्वम्, अपादानत्व अविवक्षायाम् अनेन कर्मत्वम्, अपादान विवक्षायां तु पंचमी, गोः पयसि अन्वये षष्ठी भवति। अतः परं तार्किकाः किं नाम कर्मत्वम् इति परिष्कुर्वन्ति किञ्चित्, तस्य खण्डनमधुना क्रियते। अत्र तार्किकाः कर्मत्वं तु न करणव्यापारवत्वं, तद्धि करणजन्यव्यापारवत्वं, दात्रेण धान्यं लुनाति इत्यादौ हस्तादिकरणजन्यव्यापारवति दात्रादावपि अतिव्याप्तेः। हस्तादि यत् करणं क्रियोपकारकं तज्जन्यः तदुत्पाद्यः यो व्यापारः तद्वति दात्रे दात्र व्यापारस्य करणजन्यव्यापारत्वात् तत्र अतिव्याप्तिः स्यात्। नापि क्रियाजन्यफलशालित्वं तत् इति कथयन्ति। तत्र आदौ करणव्यापारवत्वम् इति उक्तं, तन्निराकृत्य तत्र दोषसत्वात् द्वितीयं लक्षणं कथयन्ति क्रियाजन्यफलशालित्वं तत् इति। चैत्रश्चैत्रं गच्छति इत्यापत्तेः संयोग रूप फलस्य उभय कर्मकर्तृनिष्ठत्वात् इति। यथा संयोगः तदाश्रये कर्मणि तथैव कर्तरि अपि वर्तते।
एतद्वारणाय परसमवेतत्वं क्रियायां विशेषणं दीयते चेत् चैत्रश्चैत्रं गच्छति इत्यापत्तिः वार्यते। यतः चैत्रस्य नात्र परसमवेतत्वम् अपितु स्वसमवेतत्वमेव वर्तते। अनया रीत्या अत्र दोषे वारितेपि अग्रे दोषः भवति। तस्मात् इदमपि न इति मनसि निधाय स्वयं तृतीयामापत्तिं प्रदर्शयति। तृतीयामापत्तिम् इत्युक्ते तृतीयं यल्लक्षणम् उक्तं परसमवेतक्रियाजन्यफलशालित्वम् इति। तत्र परसमवेतक्रियाजन्यफलशालित्वम् इत्यपि कर्मत्वं न। कुतः? गमिपत्योः पूर्वस्मिन् देशे त्यजेश्च उत्तरस्मिन् देशे कर्मत्व प्रसंगात्। अनया रीत्या पूर्वोक्तापत्तिवारणाय नैयायिकः चतुर्थं लक्षणं कथयति। अधुना धात्वर्थतावच्छेदक फलशालित्वं हि कर्मत्वम्। तेन सर्वत्र परिहारः भवति। तथा हि तादृशं फलं च गमेः संयोगः त्यजेर्विभागः पतेः अधोदेश संयोगः। एवं चतुर्थलक्षणेन परिहारे उक्तेपि चैत्रश्चैत्रं गच्छति इति दोषः तदवस्थ एव। तत्र हि धात्वर्थतावच्छेदकफलं संयोगः इति चेत् लक्षणे व्यापार अनधिकरणत्वे सति इति विशेषणदानेन अयं दोषः वार्यते। यतः चैत्रः यथा फलाश्रयः तथैव व्यापाराश्रयोऽपि वर्तते। तस्मात् व्यापार अनधिकरणत्वं तत्र न सम्भवति इति कृत्वा धात्वर्थतावच्छेदक फलम् इति यद्वर्तते तद्रीत्या परिहारः उक्तः। अत्र तार्किकमतखण्डनम् अधुना प्रारभ्यते। धात्वर्थतावच्छेदकफलशालित्वं कर्मत्वम् इति परिष्कृतेऽपि काशीं गच्छन् पथिमृतः इत्यादौ काश्याः अनन्तरं काशीं गच्छति न प्रयागमित्यादौ प्रयागस्य ग्रामं न गच्छति इत्यादौ ग्रामस्य च तादृशफलशालित्वाभावात् एतस्य लक्षणस्य सर्वत्र अव्याप्तेः नेदं लक्षणं समीचीनं। तेन अस्मदुक्तमेव स्वीक्रियताम् इति वैयाकरणैः नैयायिकोक्तं सर्वमपि निराकृतम्। अधुना प्रसंगात् सकर्मकत्वाकर्मकत्वलक्षणम् उच्यते। तत्र सकर्मकत्वञ्च फलव्यधिकरणव्यापारवाचकत्वं फलसमानाधिकरणव्यापारवाचकत्वम् अकर्मकत्वम्। यथा अस्त्यादौ केवलं सत्तादिरेव अर्थः, फलांशस्य सूक्ष्मदृष्ट्या अपि तत्र अप्रतीतेः। अद्य देवदत्तो भवति उत्पद्यते इत्यर्थः। अत्र उत्पत्तिरूपफलं बहिः निस्सरणं च व्यापारः देवदत्तनिष्ठ एव। व्यापारमात्रवाचकत्वं वा अकर्मकत्वम्। अस्ति भवति वर्तते विद्यते इत्यादि धातुषु फलस्य सर्व दुर्ज्ञेयत्वात् सत्ता हि स्थितिरूपो व्यापार विशेषश्च। देवदत्तः अस्ति इत्यत्र देवदत्तकर्तृक सत्ता इत्येव बोधः भवति। तस्मात् तादृशबोधात् तत्र अकर्मकत्वं। पूर्वोक्तलक्षणार्थं विवेचयामः। यत्र पूर्वं यद् लक्षणमुक्तं तस्य अर्थस्य विवेचनम् अधुना क्रियते। फलव्यधिकरणो यो व्यापारः तद्वाचकत्वं सकर्मकत्वम् इति। अस्य एकत्र समन्वयं कुर्मः। पच्यादिधातुवाच्यं यत्फलं विक्लित्तिः तदधिकरणं तण्डुलादि तदनधिकरणं यद्देवदत्तादि तद्वृत्तिफूत्कारादि व्यापारवाचकत्वात् पच्यादीनां सकर्मकत्वम्। एवमेव फलसमानाधिकरणं नाम फलाधिकरण वृत्तित्वम्। यथा अस्त्यादिधातुवाच्यं तत्फलं सत्ता, यथा अस्त्यादिधातुवाच्यं यत्फलं सत्ता तदधिकरणं देवदत्तादि तदेव अधिकरणं च तदनुकूल आत्मधारणानुकूल व्यापारस्य इति तद्वाचकत्वात् अस्त्यादीनाम् अकर्मकत्वम् इति लक्षणसमन्वयः। सर्वस्यापि अभिप्रायः यत् फलव्यापारयोः एकनिष्ठतायां धातुः अकर्मकः भवति, तयोः धर्मिभेदे तु सकर्मकः भवति इति। तेन गमेः फलस्य कर्तृनिष्ठत्वेपि नैव तस्य अकर्मकत्वं फलस्य कर्मस्थत्वेन च तयोः समानाश्रयत्वाभावात्। इत्येतावता कर्मत्व विचारः समाप्तः। अधुना करणत्वनिरूपणम् आरभ्यते। तत्र किं नाम करणत्वम् इत्युक्ते स्वनिष्ठव्यापाराव्यवधानेन फलनिष्पादकत्वं करणत्वम्। इदमेव साधकतमत्वं। तथा च उक्तं हरिणा क्रियायाः परिनिष्पत्तिर्यद्व्यापारादनन्तरं विवक्ष्यते यदा यत्र करणं तत्तदा स्मृतम् इति।
नाम यद्व्यापारादनन्तरं क्रियायाः परिनिष्पत्तिर्जायते इति विवक्ष्यते तदा तत्कारकं करणम् इति अस्याः कारिकायाः आशयः। तत्र साधकतमं करणमिति सूत्रेण करणसंज्ञा विधीयते। कारकेषु यत् साधकतमं भवति तदेव कारकं करणम् इत्युच्यते। साधकतमम् इति तमघटितप्रयोगेण कारकान्तराणाम् अपेक्षया अस्य कारकस्य कश्चन उत्कर्षः बोध्यते। स च उत्कर्षः कः इत्युक्ते सर्वाण्यपि कारकाणि स्वस्वव्यापारद्वारा क्रियां जनयन्त्येव, किन्तु यद् कारकगत व्यापार अव्यवहितोत्तरं फलं जायते तच्च कारकं कारकान्तरापेक्षया उत्कृष्टमिति परिगण्यते। एवञ्च अव्यवहित प्राक्षणे फलजनक व्यापारवत्वं हि उत्कर्षः। तादृश उत्कर्षवत् कारकं करणसंज्ञं भवति इति उच्यते। एवञ्च रामेण बाणेन हतो बाली इति प्रयोगे बाणगत व्यापारो नाम शरीरस्य द्वेधिभाव संपादन रूपो व्यापारः। तत्समनन्तरमेव प्राणवियोग रूपं फलं जायते इति बाणस्य उत्कर्षात् बाणः करणसंज्ञः स्यात् इति बाणेन इति तृतीया संगच्छते। यथा तत्र बाणगतस्य शरीरद्वेधिभाव रूप व्यापारस्य अनन्तरं प्राणवियोगानुकूल क्रियायाः परिनिष्पत्ति विवक्ष्यते तदा तत्करणं स्मृतम्। एवञ्च करणं नाम फलाव्यवहित व्यापाराश्रयः इति सिद्धम्। पूर्वोक्त उदाहरणे रामेण बाणेन हतो बाली इत्यत्र कर्मप्रत्ययस्थले रामाभिन्न कर्तृनिष्ठ व्यापार प्रयोज्यः यो बाणनिष्ठः व्यापारः तज्जन्यं यत् प्राणवियोग रूपं फलं तदाश्रयः बाली इति बोधः। रामः बाणेन वालिनं हन्ति इत्यत्र कर्तृप्रत्ययस्थले तु बाणव्यापारजन्यः यः बालीनिष्ठ प्राणवियोगः तदनुकूलः रामकर्तृकः व्यापारः इति बोधः। अधुना एतावता अस्माभिः अस्मिन् पाठे ये विषयाः विचारिताः तत्र प्राचीनोक्त कारकलक्षणं तन्निराकरणं तार्किकोक्तकर्तृत्वलक्षणं तद्दूषणं ततः कर्मत्वविचारः अनन्तरं तार्किकमते कर्मत्वं नाम किं तस्य खण्डनं सकर्मकत्वाकर्मकत्वलक्षणं करणत्वनिरूपणं च इत्येते विषयाः ये प्रतिपादिताः तेषां किञ्चित् संक्षेपेण बिन्दुरूपेण उपस्थापनं क्रियते। तत्र प्राचीनोक्त कारकलक्षणं तु क्रियानिमित्तत्वं कारकत्वं तथोक्ते तु चैत्रस्य तण्डुलं पचते इत्यादो सम्बन्धिनी चैत्रेऽपि क्रियानिमित्तत्वात् तल्लक्षण अतिव्याप्तिः। अतः करोति क्रियां निष्पादयति इत्यर्थस्य भाष्ये वर्णितत्वात् क्रियानिष्पादकत्वं कारकत्वम् इति स्वीक्रियते। तार्किकोक्त कर्तृत्वलक्षणं तु कारकान्तराप्रयोज्यत्वे सति कारकचक्रप्रयोज्यत्वं तद्धि अचेतने चेतनत्वारोपेण उक्तः स्थालीपचते इत्यादि स्थले कर्तृत्व साधनाय, परंतु स्थालीस्थे यत्ने पचिना कथ्यमाने इत्यादि भाष्यात् तथार्थ अलाभात् स्थाली स्वव्यापार विशेषे स्वतंत्रा चेदपि कथमपि न देवदत्त प्रेरणां विना पक्तुं समर्था सा च कारकान्तर प्रयोज्या एव, अतः नेदं लक्षणं समीचीनम् इति कृत्वा प्रकृतधातुपात्त व्यापाराश्रयत्वमेव कर्तृत्वम् इति स्वीक्रियते। ततः कर्मत्व विचारः अधुना अग्रे सार्यते इति यदुक्तमासीत् मूले तद्रीत्या अत्रापि कर्तृत्व विचारं समाप्य कर्मत्व विचारे ये अंशाः उक्ताः तेषां संक्षेपेण अत्र निरूपणं। तत्र कर्मत्वं नाम प्रकृतधात्वर्थ प्रधानीभूत व्यापार प्रयोज्य प्रकृतधात्वर्थ फलाश्रयत्वेन उद्देश्यत्वम् इदमेव कर्मलक्षणे ईप्सिततमत्वम्। अत्र इत्थं समन्वयः हरिं भजति इत्यत्र प्रकृतधातुः भजधातुः तद्धात्वर्थ प्रधानीभूत व्यापारः भजनानुकूल व्यापारः तत्प्रयोज्यं यद् प्रकृतधात्वर्थ फलं प्रीतिरूप फलं तदाश्रयत्वेन उद्देश्यत्वं हरेः भवति इति कृत्वा लक्षण समन्वयः। सामान्यतस्तु धात्वर्थ रूप व्यापारात् फलस्य साक्षादुत्पत्तिः तथापि क्वचित् परंपरयापि भवति, यथा गां दोग्धिपय इत्यत्र पयसः कर्मत्वसिद्धये व्यापार प्रयोज्यत्व निवेशः प्रयोज्यत्वं तु साक्षात् परंपरया वा जन्यत्वं
ततः अग्रे दलसार्थक्यं तस्य विचारितं लक्षणस्य। इतः अग्रे प्रत्येकम् उदाहरणेषु कर्मलक्षणसञ्चारः कृतः। ततः तार्किकोक्त लक्षणं किं कर्मत्वस्य इत्युक्त्वा धात्वर्थावच्छेदकफलशालित्वम् इति तैः निरूपितं। तत्कर्मत्वं लक्षणे दोषसत्वात् तदपि निराकृतम्। अन्ते करणत्वविचारः प्रवृत्तः। तद्धि स्वनिष्ठव्यापार अव्यवधानेन फलनिष्पादकत्वं जनकत्वम् इदमेव साधकतमत्वम् इत्यपि। यथा च उक्तं हरिणा क्रियायाः परिनिष्पत्तिः यद्व्यापारादनन्तरं विवक्ष्यते यदा यत्र करणं तत्तदा स्मृतम् इति। यद्व्यापारानन्तरं क्रियायाः परिनिष्पत्तिर्जायते इति विवक्ष्यते तदा तत्कारकं करणं स्मृतम् इति। व्यापारवत्वे सति असाधारणकारणत्वं हि करणत्वम्। एतस्य समन्वयः विस्तरेण कृतः अत्र। ततः एकस्मिन् उदाहरणे शाब्दबोधः वर्णितः। तदित्थं रामेण बाणेन हतः बाली इत्यत्र कर्मप्रत्ययस्थले रामाभिन्नकर्तृनिष्ठ व्यापारप्रयोज्यः यो ब्राह्मणनिष्ठ व्यापारः तज्जन्यं यत् प्राणवियोगरूपफलं तदाश्रयः बली इति बोधः। तदाश्रयः बाली इति बोधः। रामः बाणेन बालिनं हन्ति इत्यत्र कर्तृप्रत्ययस्थले तु बाणव्यापारजन्यः यः बालिनिष्ठ प्राणवियोगः तदनुकूलः रामकर्तृको व्यापारः इति बोधः। अनया रीत्या अयं पाठः समाप्तः। शुभमस्तु।